व्याख्या मुद्रां करसरसिजय पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमितविषये प्लावयन्माम् आविर्भूयाद्दरगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। अद्य उदवीभ्यां तपः इति सूत्रं वर्तते, यस्य अर्थस्ति उदवीभ्याम् उपसर्गाभ्यां विशिष्टः यः तप धातुः तस्मात् आत्मनेपदस्य नियमनं भवति इति तावत् प्रतिपादितं वर्तते। उदवीभ्यां तपः इति सूत्रं तत्र अष्टाध्याय्याम् अकर्मकाच्च इति सूत्रात् अनन्तरं विहितमस्ति। समाध्येतोः तत्र उदवीभ्याम् अकर्मकात् तपः तपधातोः तत्र आत्मनेपदस्य नियमनं भवति इति ज्ञायते। तेन उत्तपते वित्तपते दीप्यते इत्यर्थः तस्य स्वरूपं जायते। अधुना अत्र भाष्यकारः किं विचारयति तावत् उच्यते। उदवीभ्यां तपः अकर्मकादित्येव। यथा पूर्वमस्माभिरुक्तम् अकर्मकाच्च इति सूत्रात् अकर्मकात् इत्यस्य अनुवृत्तिर्भवति। अतः भाष्यकारः कथयति उत्पूर्वकात् विपूर्वकात् अकर्मकात् तपधातोरेव आत्मनेपदस्य नियमनं भवति। यदा उत्पूर्वकः विपूर्वकः अयं तपधातुः सकर्मकः भवति तदा तत्र आत्मनेपदस्य नियमनं न भवति। यथा उत्तपति सुवर्णं सुवर्णकारः, अत्र सुवर्णम् इति कर्मपदं वर्तते, अतएव अयम् अत्र सकर्मकः भवति इति कृत्वा अत्र उत्तपति इति रूपं जायते, उत्तपते इति न भवति इति तात्पर्यम्। अत्र वार्तिककारः एकं नूतनं विचारं प्रस्तौति। सः कथयति भवतु नाम अयं धातुः अकर्मकः, किन्तु यदा कर्म स्वकीयम् अंगं भवति तदा सति सकर्मकेऽपि तपधातोः तत्र असति सकर्मकेऽपि तपधातौ तस्मात् आत्मनेपदस्य नियमनं भवति इति वार्तिकं तेन पठ्यते। स्वाङ्गकर्मकाच्च अर्थात् स्वाङ्गकर्मकाच्चेति वक्तव्यम्। उत्तपते पाणि वितपते पाणि उत्तपते पृष्ठम् वितपते पृष्ठम्। अत्र पाणि शब्दः अत्र द्विवचनान्तः द्वितीयान्तः वर्तते। उत्तपते पाणि वितपते पाणि। अतएव अत्र आत्मनेपदं भवति स्वाङ्गकर्मकाच्च। अर्थात् उदवीभ्यां तपः अकर्मकात् धातोः आत्मनेपदस्य नियमनं भवति। स्वाङ्गकर्मकाच्चापि उदवीभ्याम् उपसर्गाभ्यां विशिष्टः यः तप धातुः तस्मात् आत्मनेपदस्य नियमनं भवति। इति सूत्रस्य तात्पर्यम् अनेन वार्तिकेन सिद्ध्यते। तेन उत्तपते पाणि वितपते पाणि उत्तपते पृष्ठम् वितपते पृष्ठम् इति रूपं जायते। अथ उदवीभ्याम् इत्यत्र किं प्रत्युदाह्रियते? प्रत्युदाहरणम् उदाहरणम् इति विषये तत्र ज्ञातव्यं भवति। अत्र भाष्यकारः यः पृच्छति उदवीभ्याम् इत्यत्र किं प्रत्युदाहरिष्यते, एतस्य तात्पर्यं किमस्ति, किमर्थम् अयं प्रश्नः? एतस्य प्रश्नस्य
विषये तद्भाष्याशयं प्रकटयति प्रदीपकारः स कथ्ये स्वांगम इह उत्तरत्र च पूर्वसूत्रवत् स्वम अंगम गृह्यते इति न भवति देवदत्त यज्ञदत्त पाणि उत्तपत् परन्तु तत्र स्वांग कर्मकाच्य इति विषये उच्यते। स्वांगम इति ग्रहणात् स्वकीयमेव अंगम यदा परस्य अंगम भवति तदा तत्र आत्मपदस्य नियमनं भवति। देवदत्त यज्ञदत्तस्य पाणि उत्तपति यद्यपि पाणिं तु अंगवाची वर्तते किन्तु स्वांगवाची नास्ति परांगवाची वर्तते समाधेयतो अत्र न भवति। अत्र प्रत्युदाहरण विषये यः विचारः तद्विषये कयितः अस्ति किमर्थं विधिः अथ नियमः इत्यभिप्रायेण प्रश्नः। अर्थात अयं तत्र यः वर्तते नियमः सः नियमः किं विधिरूपः वर्तते अथवा नियमरूपः वर्तते इति विषये प्रश्नः। नागेशभट्टः अपि एतस्मिन् विषये किञ्चित् वक्ति यदि कर्मकर्तृत्वं विनापि अकर्मकत्वम् उत्तपेः तदा विध्यर्थम्। अर्थात विधि विषये स्वरूपं कीदृशम् आगच्छेत् नियम विषये स्वरूपं कथम् आगच्छेत् इति विषये विचारः। अर्थात यदि कर्मकर्तृत्वं विनापि अर्थात कर्मकर्तरिति तत्र अकर्मकत्वं कदापि भवितुमर्हेत् किन्तु कर्मकर्तृत्वं विनापि यदा अकर्मकत्वम् उत्पूर्वक्तपधातुः भवति चेत् तर्हि सः धातुः तत्र विध्यर्थः भवति तत्कार्यं विध्यर्थं भवति चेत् कर्मकर्तरि अकर्मकत्वं कर्मकर्तरि एव कर्मकत्वं भवति अन्यत्र न भवति चेत् तर्हि नियमार्थं भवति इति तस्य तात्पर्यं वर्तते। अत्र नियमपक्षवादी यः वर्तते सः तत्र समादधाति निष्टप्यते इति प्रत्युदाहरणं भवति एतत्। उद्भिभ्यां तपः आत्मपदमेव न यगादीति नियमः अनेन क्रियते। उद्भिभ्यां तप इत्यत्र आत्मपदमेव न यगादीति नियमः अर्थात आत्मपदमेव भवति न यगादीति न अर्थात यगादीनामपि विधानं भवति। नियम पक्षे यगादि निवृत्तिः फलम् अर्थात नियम पक्षे यगादि निवृत्तिर्भवति यगादि न भवति केवलम् आत्मपदमेव भवति इत्यात्पर्यम्। तत्र उदविभ्याम् अत्र यदा उदविभ्यां तपात्मपद न यगादि भवति तर्हि अत्र निष्टप्यते इति रूपं कथं स्यात्। तो सामान्यतः उदविभ्यां तपः आत्मपदमेव भवति यगादि न भवति किन्तु अनेन सूत्रेण नियमः क्रियते तेन नियमस्य सत्त्वात् तत्र यगादि अपि भवति इति कृत्वा निष्टप्यते इति उदाहरणमत्र दत्तं वर्तते इति तात्पर्यम्। पुनः शृण्वन्तु अत्र निष्पूर्वक उत्पूर्वक विपूर्वक तपधातोः आत्मपदमेव भवति यगादि न भवति अतएव निपूर्वक यम तपधातोः अत्र उदाहरणं प्रत्युदाहरणत्वेन दत्तं वर्तते निष्टप्यते इति निष् इति निष्पूर्वक एवं प्रत्युदाहरणं वर्तते अत्र उत्तप्यते वितप्यते इति उदाहरणम् अत्र न दत्तं वर्तते। किं पुनः कारणात्मे पदमेव उदाह्रियते न पुनः परस्मैपदं प्रत्युदाह्रियं स्यात्। प्रत्युदाहरण विषये आत्मपदमपि भवितुमर्हति यथा परस्मैपदं भवति किन्तु आत्मपदमेव तस्य उदाहरणं भवता दीयते परस्मैपदस्य प्रत्युदाहरणं कथं न दीयते परस्मैपदं प्रत्युदाह्रियं स्यात्। एतस्मिन् विषये उच्यते तपिः अयम् अकर्मकः अयं तप धातुः अकर्मकः वर्तते। अकर्मकश्चापि सोपसर्गाः सकर्मकाः भवन्ति किन्तु अकर्मकाः अपि धातवः यदा सोपसर्गाः भवन्ति तदा सकर्मकाः भवन्ति। न चान्तरेण कर्मकर्तारः सकर्मकाः कर्मकाः भवन्ति किन्तु ते अकर्मकाः धातवः कर्मकर्तृ प्रक्रियां विहाय ते सकर्मकाः अकर्मकाः न भवन्ति इत्यर्थः। अस्मात् हेतोः
अत्र अनेन सूत्रेण नियमः क्रियते। यदुच्यते न चान्तरेण कर्मकर्तारं सकर्मकाः कर्मकाः भवन्ति अन्तरेणापि सकर्मकर्तारं सकर्मकाः भवन्ति। भगवान् यत् कथ्यते यत् तत्र कर्मकर्तारं विना अकर्मकाः सकर्मकाः न भवन्ति, किन्तु इत्थं दृश्यते अन्तरेणापि कर्मकर्तारं सकर्मकाः कर्मकाः भवन्ति। इत्थमपि दृश्यते यत् कर्मकर्तारं विनापि सकर्मकाः कर्मकाः भवन्ति। यथा वह धातु प्रापणे भारं वहति इति रूपेण सकर्मकः भवति, किन्तु नदी वहति इत्यत्र अकर्मकः भवति। अर्थभेदेन धातुः अकर्मकः भवति। अत्र भारं भवति इत्यत्र सकर्मकः, तस्मान् निष्टपति इति प्रत्युदाहरणं तत्र वक्तुं शक्यते। तात्पर्यम् इत्थमस्ति यत् अयं धातुः यदा उत्पूर्वकात् भवति विपूर्वकात् भवति अकर्मकः भवति, तत्र अतएव प्रत्युदाहरणरूपेण निष्टप्यते इति रूपं दत्तम्। अकर्मकाश्चापि सोपसर्गाः अकर्मकाः भवन्ति, किन्तु कर्मकर्तारं विना सकर्मकाः ये धातवः सन्ति ते अकर्मकाः न भवितुमर्हन्ति। अतएव तत्र प्रश्नः भवति यदुच्यते न चान्तरेण कर्मकर्तारं सकर्मकाः कर्मकाः भवन्ति, किन्तु एवं भूतः विप्रयोगः दृश्यते यत् कर्मकर्तारं विनापि सकर्मकाः धातवः अर्थभेदेन अकर्मकाः भवन्ति। यथा नदी वहति अत्र वह धातु अकर्मकः भवति, भारं वहति इत्यत्र सकर्मकः भवति। तत्र मेघाः जलं वर्षन्ति इत्यपि भवति, मेघाः वर्षन्ति इत्यपि भवति। एवं रूपेण तत्र तादृशः प्रयोगः दृश्यते। अत्र कैयटः एतस्य किञ्चित् व्याख्यानं विदधाति। सः कथयति तदेवं ज्वलनवृत्तिः तपिः अकर्मकः। ज्वलनवृत्ति उत्तपते ज्वलति इत्यर्थः, अर्थात् ज्वलति इत्यर्थे विद्यमानः तप धातुः तत्र अकर्मकः भवति, किन्तु संतापने विलापने च स अकर्मकः भवति। अर्थभेदात् तत्र यथा वह धातुः प्रश्रवणे अर्थे तत्र अकर्मकः भवति, किन्तु प्रापणार्थे सः सकर्मकः भवति। एवमेव तपधातुः यदा ज्वलनवृत्तिः भवति अर्थात् ज्वलनार्थे भवति तदा सः अकर्मकः भवति, किन्तु संतापने यदा भवति विलापने यदा भवति तदा सकर्मकः भवति। कर्मकर्तरि विषये तत्र यक्षिणोः प्रतिषेधः भवति तपोनुतापे च इति सूत्रेण, किन्तु तत्र कर्मकर्तरि प्रक्रियायां णी श्रन्थि ग्रन्थि ब्रू आत्ने पदाकर्मकाम् उपसंख्यानम् इति सूत्रेण तत्र अकर्मकत्वं सिद्ध्यति। अतएव अत्र भाष्यकारः कैयटः लिखति कर्मकर्ता तु यक्षिणोः प्रतिषेधे णी श्रन्थि ग्रन्थि इति वचनेन यक्षिणौ प्रतिषिद्धौ तत्र यक्षिणोः प्रतिषेधः भवति। तत्र कर्मकर्तरि प्रक्रिया एवं विचारः अत्र उद्विभ्यां तपः इति सूत्रे समागतः। अग्रे सूत्रं वर्तते आंगो यमहनः। आंगो यमहनः इति सूत्रस्य अपि अर्थः स एव यत्र आंग पूर्वकात् यम धातोः गम धातोः आत्मपदस्य नियमनं भवति, तेन आयच्छते आहते इति रूपम् एतस्य जायते। यत्र अयम् अकर्मकः न भवति अर्थात् तत्र तादृशः अर्थः तस्य नास्ति, तेन परस्य शिर आहन्ति अत्र न भवति। एवं तत्र विचारः सञ्जातः सिद्धान्तकौमुद्यां। भाष्यकारेण उच्यते अकर्मकादित्येव अर्थात् अकर्मकादेव आंग पूर्वकात् यम धातोः हन धातोः तत्र आत्मपदस्य नियमनं भवति, तेन अत्र अन्यत्र न भवति। यथा आयच्छति रज्जुं कूपात्, आयच्छति रज्जुं कूपात् अत्र आंग पूर्वक यम धातुः अकर्मकः भवति, सकर्मकः भवति। तस्मात् हेतोः अत्र आयच्छति इति रूपं जायते, आयच्छते न भवति। एवं आहन्ति वृषलं पादेन,
अत्रापि सकर्मकः अयं धातुः वर्तते आङ्पूर्वकं धातुः अस्माद्धेतुः अत्रापि आत्मनेपदं न भवति किन्तु अत्रापि भाष्यकारः स्वीकरोति वार्तिककारः भवतु नाम अयम् आङ्पूर्वकः यम धातुः न धातुः अकर्मकः तस्मादेव आत्मनेपदस्य नियमनं जायते किन्तु एतौ धातु यदा स्वाङ्गकर्मकाः भवतः तदापि ताभ्याम् आत्मनेपदस्य नियमनं भवति स्वाङ्गकर्मका च इति वक्तव्यम् इति वार्तिककारस्य कथनं वर्तते अतः आयच्छते पाणी आहते पाणी उदर आहते उदरम अत्रापि आत्मनेपदस्य नियमनं भवति एवं आंगो यमहनः इति सूत्रस्य व्याख्यानं भगवता भाष्यकारेण कृतम् अग्रे सूत्रं वर्तते समोगमृच्छिभ्याम् एतस्यापि तात्पर्यं किं वर्तते समपूर्वकात् गम धातोः ऋच्छ धातोः आत्मनेपदं पदस्य नियमनं भवति इति सूत्रार्थः एतस्य उदाहरणं वर्तते संगच्छते संगमिशिष्ट संगंशिष्ट समगत समगंस्त एवं समृच्छते एवं रूपेण एतस्य प्रयोगाः सर्वत्र दर्शिताः सन्ति भाष्यकारः वार्तिककारः उभौ अपि किञ्चित् अत्र विशिष्टं विचारं तत्र प्रस्तुतः कः विचारः स वर्तते समोगमादिशि विधि प्रच्छि स्वरतीनाम् उपसंख्यानम् अर्थात् संपूर्वकात् गम धातोः ऋच्छ धातोः एव आत्मनेपदं न भवति अपितु संपूर्वकात् तत्र गम ऋच्छ धातोः धातुभ्यां सह विद धातोः प्रच्छ धातोः स्वर धातोः एतेषामपि समावेशः कार्यः अन्यथा तत्र स्वरूप सिद्धिन्यस्य तो समोगमादिषु विधि प्रच्छ स्वरतीनाम् उपसंख्यानम् अर्थात् एतेषामपि धातूनां तत्र गमादिषु गणना करणीया तेन एते प्रयोगाः सिद्ध्यन्ते संवित्ते संपृच्छते संस्वरते अतः एतेषां प्रयोगाणां साधनाय अत्र संपूर्वकात् गम ऋच्छिभ्यां धातुभ्यां सह विधि धातोः प्रच्छ धातोः स्वर धातोः एतेषामपि गणना करणीया एवं रूपेण अत्र व्याख्यानं जायते एवमेव अग्रे सूत्रं वर्तते आर्तिश्रुदृशिभ्यश्च अर्थात् अत्रैव ऋगतौ धातोः श्रुश्रवणे धातोः दृशिर्प्रेक्षणे धातोः एतेषामपि ग्रहणं करणीयम् तेन अर्ति अर्थात् ऋ धातोः मा समृत मा समृषातां मा समृषत इति रूपं जायते एवं श्रु धातोः संसृणुते इति रूपं जायते दृश् धातोः संपश्यते इति रूपं जायते फलतः संपूर्वकेभ्यः एतेभ्यः धातुभ्यः आत्मनेपदं भवति समोगमिच्छिभ्याम् इति सूत्रेण गम ऋच्छ विद प्रच्छ स्वर रि श्रु दृश् एतेषां धातूनां समेषां ग्रहणं करणीयम् एतेभ्यः सर्वेभ्यः संपूर्वकेभ्यः धातुभ्यः आत्मनेपदस्य नियमनं भवति प्रयोगाश्च तत्र दत्ताः सन्ति एवमेव अत्र धातुद्वयस्य सोपसर्गस्यापि तत्र उल्लेखः वर्तते उपसर्गादस्त्युह्योर्वावचनम् अर्थात् भवत् तत्र कस्मादपि उपसर्गात् विशिष्ट यः अस् भुवि धातुः अथ च ऊह वितर्के धातुः अतएव अस्त्युह्योर् इति लिखितम् अतः ऊह वितर्के इति धातुः अस् भुवि इति धातुः ससोपसर्गः वर्तते विकल्पेन तत्र आत्मनेपदस्य नियमनं भवति उपसर्गात् अस्त्युह्योर्वेति वक्तव्यम् निरस्यति निरस्यते समूहति समूहते एवं रूपेण एतेषां विवरणम् अत्र दर्शितं वर्तते इत्थं विचारः एतस्य सूत्रस्य अत्र सञ्जातः अग्रे विचारः वर्तते
आंग उद्गमने इत्यस्य आंग उद्गमने इति धातोः तत्र अत्र आंग उद्गमने इत्यत्र एतस्य सूत्रस्य कः अर्थः पूर्वं विचार्यते। अत्र आंग उद्गमने इति सूत्रस्य अर्थः भवति तत्र आंग पूर्वकात् तत्र गमनार्थक धातोः तत्र उद्गमने अर्थे उद्गमने नाम तत्र उदयार्थे आत्मनेपद से नियमनं भवति। प्रयोगः तत्र दत्तः वर्तते आक्रमते सूर्यः। आक्रमते सूर्यः अर्थात् उदयति इति सूर्यः, सूर्यः उदयति इति अर्थः भवति। तो एवं तत्र वक्तव्यम्। किन्तु प्रश्नः भवति उद्गमनं तु कस्यापि भवितुमर्हति। किं सर्वेषु उद्गमनेषु अर्थेषु एतस्य सूत्रस्य प्रवृत्तिर्भवति वा, अन्यथा तत्र कस्मिंश्चित् एकस्मिन् स्थले एव भवति इति प्रश्नः भवति। एतस्मिन् विषये वार्तिककारः कथयति ज्योतिषाम् उद्गमने अर्थात् यदा ज्योतिषाम् उद्गमनं भवति तदैव तेषाम् उद्गमने आंग पूर्वकात् गमनार्थक धातोः तत्र आत्मनेपदस्य नियमनं भवति इति एतस्य तात्पर्यं जायते। अत्र वस्तुतः वृत्तिसर्गतायनेषु क्रमः इति धातोः क्रम धातोः अत्र अनुवर्तनं भवति। अतः आंग उद्गमने इत्यत्र क्रम इति धातोः तत्र सत्वात् आंग पूर्वकात् क्रम धातोरेव तत्र आत्मनेपदस्य नियमः भवति। सर्वेषां गमनार्थक धातूनां विषये अयं विचारः नास्ति इति कृत्वा अत्र एवं विचारणीयमस्ति यत् आंग पूर्वकात् क्रम धातोः ज्योतिषाम् उद्गमने अर्थे आत्मनेपदस्य नियमः भवति। तेन सूर्यः आक्रमते इति रूपं जायते। अतएव भाष्यकारः अत्र ज्योतिषाम् उद्गमने इति वार्तिकस्य व्याख्यानं विधाते ज्योतिः उद्गमने इति वक्तव्यम्। इहमा भूत आक्राम्यति धूमः हर्यवत्तलात् इति एवं विचारः अत्र संजातः। उच्यते अग्रे अपरं सूत्रमस्ति। एतस्यापि सूत्रस्य व्याख्यानं विधाय व्यक्तवाचां समुच्चारणे अत्र व्यक्तवाचां समुच्चारणे इति सूत्रं वर्तते। व्यक्तवाचां समुच्चारणे इत्यादि सूत्रस्य तात्पर्यं वर्तते। अर्थात् एतस्य अर्थः अस्ति यत् मनुष्यादीनां सम्भूयोच्चारणे वद धातोः आत्मनेपदं भवति। अत्र उदाहरणं वर्तते संप्रवदन्ते ब्राह्मणाः इति तत्र विचारः जायते। एवं मनुष्यादीनां सम्भूय उच्चारणे व्यक्तवाचाम् उच्चारणे एतस्य विषये भूयान् विचारः व्यक्तवाच इति पदेन कस्य ग्रहणं स्यात् किं वा एतस्य स्वरूपम् इति भूयान् विचारः अत्र कृतः वर्तते भगवता भाष्यकारेण। अतएव तादृशः प्रश्नोऽपि भवति व्यक्तवाचाम् इति किमर्थम्, व्यक्तवाचाम् इत्यस्य किं तात्पर्यं वर्तते, किमर्थम् इदम् उच्यते व्यक्तवाचाम् इति। यतोहि अत्र ये उच्चारणं विदधति तेषां समेषां व्यक्तम् उच्चारणे भवति। तर्हि पृथक्तया व्यक्तोच्चारणस्य किं तात्पर्यं वर्तते इति प्रश्नः। व्यक्तवाचाम् इति किम् अर्थः, किमर्थम्? यतोहि वरतनु प्रवदन्ति कुक्कुटाः, तो वरतनु प्रवदन्ति कुक्कुटाः इत्यत्रापि तेषां कु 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 इति तत्र ध्वनि भवति कुक्कुटानामपि, तो ते तथा वदन्ति, तेषां कु कु ध्वनेः ज्ञानं भवति, फलतः तेषां व्यक्त उच्चारणं जायते। उच्यते व्यक्तवाचाम् इत्युच्यमानेऽपि अत्र प्राप्नोति। एतेपि हि व्यक्तवाचः आतस्य व्यक्तवाचः, यतो हि एते व्यक्तवाचः वर्तन्ते
तर्हि कुक्कुटेन उदिते उच्यते कुक्कुटो वदति इति कथम उच्यते? अन्य अत्रापि कुक्कुटो वदते इति स्यात्, अथवा कुक्कुटाः संप्रवदन्ते इति स्यात्। तर्हि व्यक्तवाचाम इत्यस्य किं तात्पर्यम्? एवं तर्हि भाष्यकारः एतत् समाधानं विदधाति। एवं तर्हि व्यक्तवाचाम इत्युच्यते सर्व एव हि व्यक्तवाचः, येषां वाचां श्रवणं तत्र येषां यासां वाचां श्रवणं भवति, सर्वाः ताः वाचः तत्र व्यक्तोच्चारण विषयाः भवन्ति। फलतः तत्र व्यक्तवाचाम इत्यस्य तात्पर्यं किं स्यात्? सर्व एव हि व्यक्तवाचः, तत्र प्रकर्ष गतिः विज्ञास्यते। व्यक्तवाचाम इत्यस्य तत्त्वात् अत्र काचन प्रकर्ष गतिः विज्ञास्यते। साधीयो ये व्यक्तवाचः इति, ये व्यक्तवाचः साधीयः सन्ति। के च साधीयः? येषां वाचि अकारादयः वर्णाः व्यज्यन्ते। येषां वाचि तत्र अकारादयः वर्णाः तेषां व्यञ्जनं भवति। अत्र भाष्यकारः व्यज्यन्ते इति उक्तवान्, न तु उच्चार्यन्ते इति व्यक्तवान्। यतोहि अत्र तेषाम् अकारादीनां तत्र व्यञ्जनमेव भवति। उच्चरितः यः ध्वनिः, तस्मात् ध्वनेः अकारादयः वर्णाः तत्र व्यङ्ग्याः वर्तन्ते, न चैतेषां वाचि अकारादयः वर्णाः व्यज्यन्ते। किन्तु कुक्कुटादीनां पक्षिणां पशूनां वा तत्र या वाक् वर्तते तत्र अकारादयः वर्णाः न व्यज्यन्ते। तर्हि कथम् अत्र व्यक्तवाचः एतेषां स्वरूपं भवितुमर्हति? अनेन ज्ञायते सामान्यः या व्यक्तावाच स अत्र न गृह्यते, तत्साधीयः व्यक्तवाक् अत्र गृह्यते। अतएव अत्र तेषां येषाम् उच्चारणे अकारादयः वर्णाः प्रतीयन्ते, सा एव वाक् तत्र व्यक्तवाक् इति विषये तस्याः ग्रहणं कर्तुं शक्यते। अतएव एतेषामपि वाचि यद्यपि अत्र एवं भूतः प्रश्नः भवितुमर्हति, यथा तत्र ये पशवः सन्ति, ये च पक्षिणः सन्ति, ते उच्चारयन्ति यत् तत्र उच्चारणे यः ध्वनिः भवति सापि ध्वनिः अकारादिरूपा एव वर्तते। यथा तत्र अजः मा इति वक्ति, गौः तत्र तस्य स्वरः तस्य वाक् भिन्ना भवति। एवं अन्येषाम् अपि तादृशी तत्र प्रतीतिः तथा जायते ककारादिरूपेण अकारादिरूपेण। अतएव भाष्यकार एतेषामपि वाचि अकारादयः वर्णाः व्यज्यन्ते, आतस्य व्यज्यन्ते। एवं यः कुक्कुटाः कुकुड् इति, अर्थात् कुक्कुटाः कुकुड् इति करोति, तदा उच्यते तथा सा वाक् नास्ति। यतोहि ते तथा विचारं विधाय नोच्चरन्ति, तादृशम् उच्चारणं न कुर्वन्ति ते। वयं तं ध्वनिं श्रुत्वा तस्य अनुकरणं कुर्मः। अतएव भाष्यकारः तत्र समाधाने वदति नैवं ते आहुः अनुकरणम् एतत् तेषां, ते पशवः पक्षिणः तादृशं व्यक्तं ध्वनिं नोच्चारयन्ति, अपि तस्य अनुकरणं वयं कुर्मः। यत् अयं कुक् इति भवति, कुक्कुटः, एवं तत्र अन्ये तत्र पशवः पक्षिणश्च तं ध्वनिम् उच्चारयन्ति। यत्र ककारादेः प्रतीतिः जायते अकारादेः प्रतीतिः जायते, किन्तु सा प्रतीतिः अनुकरणरूपा अस्ति, तादृश उच्चारणरूपा नास्ति। अनुकरणमेव एतेषाम्।
इति तत्र समाधाय अग्रे भाष्यकारः कथते अथवा नैवं तत्र विज्ञायते व्यक्ता वाक् येषां तो इमे व्यक्तवा, अर्थात व्यक्ता वाक् वाणी येषां ते व्यक्तवाचा इति व्यक्तवाचाम इत्यस्य अर्थः न क्रियते। तर्हि कः अर्थः? कथं तर्हि? व्यक्ता वाचि वर्णः येषां तो इमे व्यक्तवाच, माने व्यक्ताः वर्णाः वाच येषां, व्यक्ताः वाच अर्थात येषां वाण्यां तत्र ये वर्णाः ते व्यक्ताः भवन्ति कस्यापि अर्थविशेषस्य बोधकाः भवन्ति एवं रूपेण उच्चरिताः सन्ति त इमे व्यक्तवाच, तैव व्यक्तवाच तथा उच्चारणं तत्र मनुष्याः एव कर्तुम् अर्हन्ति, अथवा तत्र मनुष्यवत् ये सन्ति ते तथा प्राणिनः कर्तुम् अर्हन्ति, अन्ये प्राणिनः कर्तुम् अर्हन्ति। एवं रूपेण व्यक्तवाचां समुच्चारणे इत्यस्य तात्पर्यम् अत्र भगवता भाष्यकारेण वस्तुतः व्यक्तवाचाम् इति पदस्य सम्यक् विचारं भाष्यकारेण विहितः। अग्रे तावत् अपरं सूत्रं वर्तते, अवाद्ग्रह इति सूत्रमस्ति। अवाद्ग्रह इति सूत्रस्य किं तात्पर्यम्? अपूर्वक ग्री धातोः आत्मनेपदं भवति, आत्मनेपदस्य नियमनं भवति, तत्र अवगीरते एवं तस्य तत्र उदाहरणं भवति। अत्र भाष्यकारः वार्तिककारः एतं सूत्रं तत्र एतत् सूत्रं व्याख्यातः अवाद ग्रो गिरते इति वार्तिककारस्य कथनमस्ति। अवाद ग्रो इत्यत्र गिरते इति वक्तव्यं गृणातेर्माभूत्, अर्थात ग्री धातुः तत्र द्विविधः। तत्र एकः ग्री धातुः भवति तत्र तुदादिगणे, यस्य गिरति गिरतः गिरन्ति इति रूपं चलति। एकः ग्री धातुः वर्तते क्रियादिगणे, यस्य गृणाति गृणीतः गृणन्ति इति रूपं चलति। तो अत्र अवाद्ग्रह अत्र ग्री धातु विषये कस्य ग्रहणं करणीयम्? तत्र ग्री धातोः तुदादिगण पठितस्य अथवा ग्री धातोः क्रियादिगण पठितस्य कस्य ग्रहणम् अत्र करणीयम् इति तत्र काचन जिज्ञासा भवति। तस्मिन् विषये वार्तिककारः कथते अवाद्ग्रोः गिरते, अर्थात यस्य गिरते इति इत्यस्य किं तात्पर्यम्? अर्थात अत्र गिरति इति रूपम् अत्र इकस्त्विपो धातुनिर्देशे, धातुनिर्देश विषये तत्र इक् प्रत्ययः भवति, तत्र तिप् प्रत्ययः भवति। तो तिप् प्रत्ययस्य गिरति इति रूपं जायते। अत्र तिप् प्रत्ययः कृदन्तः अस्माद् कृत प्रत्ययः वर्तते, फलतः तस्य गिरति इति रूपं भवति। अवाद ग्रो गिरते अर्थात अत्र अवात ग्री धातु ग्रहण विषये गिरते ग्रहणं करणीयम्, अर्थात ग्री धातोः ग्री तत्र यः ग्री धातुः तत्र सुदादिगणे पठितः वर्तते तस्य ग्रहणं करणीयम्, क्रियादिगण पठितस्य ग्रहणं न करणीयम् इति तात्पर्यम्। तो अवाद्ग्रह इत्यत्र गिरते इति वक्तव्यं गृणातेर्माभूत्। अत्र प्रश्नः भवति, तर्हि तो अवाद्ग्रह अवाद्गिरते इति सूत्रं भवेन्नाम? अवाद्गिरते अवाद्ग्रह इति यत् सूत्रं वर्तते तर्हि अवाद्गिरते इति सूत्रं करणीयम्, तदैव तत्र भ्रमस्य निवारणं स्यात्। अन्यथा तु भ्रमः स्यादेव। अत्र भ्रमः किं सन्देहः स्यात्। कोटिद्वयावगाहि ज्ञानं सन्देहः। अत्र ग्री धातोः ग्रहणं स्यात् तुदादिगण पठितस्य आवश्यक क्रियादिगण पठितस्य, अत्र द्वयोः सत्त्वात् कोटिद्वयावगाहि ज्ञानं भवति, अत्र संशयः भवति, सन्देहः भवति। कस्य गिरतेः इति पाठः स्यात्, अवाद् गिरतेः इति सूत्रं स्यात्, तर्हि न कश्चन अत्र संशयः स्यात्। अतएव अवाद् ग्रोः गिरतेः इति तत्र वदति। अतएव तादृशी जिज्ञासा भवति भाष्यकारस्य, तत्तर्हि वक्तव्यम् एवं रूपेण।
भाष्यकारस् तत्र भाष्यकारस्य एतस्याः जिज्ञासायाः समाधानं तत्र स्वयमेव वार्तिककारः भाष्यकारश्च तत्र प्रस्तुतः न वा प्रयोगाभावात् न वा वक्तव्यं प्रयोगाभावात् अवाद्ग्रह इत्युच्यते न च अपूर्वस्य गृणातेः प्रयोगोऽस्ति इति साधिकारं वदति भाष्यकारः कात्यायनश्च वदति यत् न वा प्रयोगाभावात् यतो हि एते सर्वे ऋषयः त्रिकालज्ञाः ते जानन्ति कस्य कस्य धातोः कस्मिन् कस्मिन् अर्थविशेषे कस्मिन् कस्मिन् स्वरूपे प्रयोगः भवितुमर्हति। अतएव अस्माकं सिद्धान्ते पाणिनिः पतञ्जलिः कात्यायनः एते सर्वेपि लक्ष्यैकचक्षुष्काः सन्ति। लक्ष्यं दृष्ट्वैव तस्य साधुत्वविषये निर्णयं कुर्वन्ति। वयं च वराकाः लक्षणैकचक्षुष्काः तेषां सूत्रग्रन्थं भाष्यग्रन्थं वार्तिकग्रन्थं दृष्ट्वा तदनुसारेण प्रयोगस्य साधुत्वं परिज्ञाय कथयामः यत् अयं प्रयोगः साधुः अयं प्रयोगः असाधुः। किन्तु केवलं लक्ष्यं दृष्ट्वा वयं तस्य साधुत्व विषये निर्णयं कर्तुम् अक्षमाः स्मः। तस्मात् हेतोः अत्र साधिकारेण वदति वार्तिककारः न वा प्रयोगाभावात् अर्थात ग्री धातु यः वर्तते क्रादिगणे तस्य अपूर्वकात् अवगृणीते इत्येवं प्रयोगः न कुत्रापि प्रसिद्धः वर्तते। अर्थात न केनापि शिष्टेन तादृशः प्रयोगः विहितः। अस्माकं तु अयं राद्धान्तः वर्तते यत् प्रयुक्तानाम् अन्वाख्यानं न प्रयुक्तानां यदा तस्य प्रयोगः एव नास्ति तदा तस्य साधुत्व विचारः कथं स्यात्। अतएव वार्तिककारः कथयति न वा प्रयोगाभावात् तथैव भाष्यकारः अपि व्याख्याति न वा वक्तव्यं प्रयोगाभावात् अवाद्ग्रह इत्युच्यते न च अपूर्वस्य गृणातेः प्रयोगोऽस्ति इति अत्र विचारः भवति। एतस्य व्याख्यानमपि कैयटः सम्यक् विदधाति। स कथयति नियत विषयत्वात् केषाञ्चित् क्रिया विशेषणानां नियत विषय अर्थात् क्रिया विशेषणानां केषाञ्चित् नियत विषयत्वात् नियत विषयत्वं तत्र केषाञ्चित् क्रियाणां वर्तते येषां सर्वत्र प्रयोगः न भवति। केषाञ्चित् इत्युक्त्या तत्र अनेकाः क्रियाः एवं भूताः यासां सर्वत्र प्रयोगः भवतु अर्हति। किन्तु केषाञ्चित् क्रियाणां तत्र प्रयोगविषयाः नियताः भवन्ति तत्र तेषां प्रयोगः भवति सर्वत्र न भवति इत्यर्थः। तो यथोर्यादयः कृभ्यस्तु विषयः एव इति भावः। तो यथा उर्यादयः यथा ऊरी करोति एवं रूपेण तेषां कृभ्यस्तु विषयः एव प्रयोगः ऊरी करोति ऊरी भवति ऊर्यस्ति एवं रूपेण तादृशः प्रयोगः भवति सर्वत्र तादृशः प्रयोगः न भवति। तथैव एतस्य तत्र क्रादिगणपस्थितस्य अपूर्वकस्य गृ धातु विषये अपि ज्ञेयम् इति तात्पर्यं वर्तते। अग्रे तत्र सूत्रं वर्तते समस्तृतीया युक्तात्। समस्तृतीया युक्तात् इति सूत्र विषये विचारः क्रियते। अत्र समस्तृतीया युक्तात् इति सूत्रस्यापि तात्पर्यं तथैव वर्तते यत् यतो हि अत्र उदश्चरः सकर्मकात् इति सूत्रात् तत्र चर धातोः अत्र अनुवर्तनं भवति। तो चर धातोः अनुवर्तनात् अत्र समपूर्वकात् चर धातोः तदैव आत्मनेपदस्य नियमः भवति यदा सः धातुः या तत्र तेन धातुना निष्पन्नः यः शब्दः
सः तृतीयान्तेन पदेन युक्तः स्यात्। यदा तृतीयान्तेन पदेन युक्तः भवति तदैव तस्मात् संपूर्वकात् चर धातोः तत्र आत्मनेपदस्य नियमनं भवति। अत्र प्रश्नः भवति यदा संपूर्वक चर धातुः स्वतन्त्रेण प्रयुज्यते तदा कथं तृतीयया युक्तस्य प्रयोगः स्यात्, तृतीयान्तेन युक्तः प्रयोगः स्यात्। तो अत्र उच्यते यतो हि साधुत्व विधाने पक्षद्वयम्, एकः पक्षः पद संस्कार पक्षः, एकः वाक्य संस्कार पक्षः। यद्यपि पद संस्कार पक्षे तत्र तृतीया युक्तत्वं न भवितुमर्हति, किन्तु वाक्य संस्कार पक्षे तथा भवितुमर्हति। यथा रथेन संचरते इति प्रयोगः वर्तते। अत्र रथ शब्दः एवं संपूर्वक चर धातुः। रथ शब्दात् अत्र तृतीया विभक्ति तत्र करणस्य संचरण विषये करणत्वेन विवक्षितत्वात् तस्य करणसंज्ञा भवति। अनन्तरं तस्मात् तृतीया व्यक्ति भवति। तथैव अत्रापि संपूर्वक चर धातोः तृतीयान्तत्वेन संभाव तत्र भावि काले तृतीयान्तेन युक्ततायाः सत्वात् अत्र संपूर्वक चर धातोः अनेन सूत्रेण आत्मनेपदस्य नियमनं भवति। तदा रथेन संचरते इति अयं प्रयोगः वाक्य संस्कार पक्षे भवति। पद संस्कार पक्षे एतस्य तत्र प्रयोगः न भवितुमर्हति इति अनेन सूत्रेणैव तथा सिद्ध्यति। इत्थम् अत्र विचारः वर्तते। अत्र तृतीया युक्तात् इति विषये अतएव विचारः भवति, कथं तृतीया युक्तत्वम् एतस्य भवितुमर्हति। अतएव प्रश्नः अपि भाष्यकारः कथयति तृतीया युक्तात् इति किमर्थम्। अत्र तृतीया युक्तात् इति किमर्थम् इति प्रश्नः एव कथं जायते। यद्यपि अयं विचारः अस्माभिः सूत्ररूपेण श्रावितः वर्तते, तथापि तत्र भाष्यदृष्ट्या प्रदीपकारदृष्ट्या उद्योतकारदृष्ट्या अत्र कः विचारः भवितुमर्हति इति तावत् अस्माभिः अवश्यमेव तत्र श्रोतव्यं वर्तते। धातोस्तृतीया योगाः संभवात् तदर्थेन योगे भाव्यम् आत्मनेपदेन च सर्वत्र चरत्यर्थे संभवति अभिप्रायेण तृतीया युक्तात् इति किमर्थम्। अर्थात धातोः तृतीया योगा संभवात्। धातोः तृतीय तो धातोः यदा वयं तत्र शब्दस्य प्रयोगस्य साधुत्वं कुर्मः तदा तृतीयाया योगः असंभवः भवति। यतो हि अत्र करणसंज्ञा पूर्वं कथनीया भवति। तो साधकतमं करणम् इति सूत्रं वर्तते। तो तत्र साधकतमं करणम् इति यत् सूत्रं वर्तते तत्र क्रियासिद्धौ प्रकृष्टोपकारकं कारकं करणस्य संज्ञं स्यात् इति तत्र सूत्रस्य अर्थः वर्तते। तत्र प्रयोग विषये तत्र साध्यक्रिया विवक्षिता वर्तते, न तु सिद्धक्रिया। अत्र सिद्धक्रिया न साध्यक्रिया नास्ति। संचरते इति रूपः तस्मिन् समये तत्र करणत्वम् एव न भवितुमर्हति, यतो क्रिया सिद्धो प्रकृष्टोपकारकं यत् कारकं तत् करणसंज्ञं भवति। तो करणस्य असंभवात् तत्र तृतीया धातोः तृतीया योगा संभवात् इति तात्पर्यं वर्तते। तदर्थेन योगे भाव्यं, तदर्थेन क्रियार्थेन योगेन भाव्यं, तदर्थेन योगेन भाव्यम् आत्मनेपदेन अर्थात् नेपदं तदैव भवितुमर्हति यदा तत्र तृतीयार्थेन भवितुमर्हति। तत्र सः योगः कुत्र भवति, स च सर्वत्र चरति अर्थे संभवति। चरति अर्थे भवितुम् अर्हति यदा तस्य तादृशः प्रयोगः स्यात् इति सर्वम् आदाय तृतीया युक्तात् इति किमर्थम् इति प्रश्नः सञ्जातः। एतस्य उद्योतकारः व्याख्यानं विदधाति। तृतीया योगाभावे आत्मनेपद निवृत्त्या तस्य चारितार्थ्यात् प्रश्नानुपपत्तिम् आशंक धातु इत्यर्थः। तृतीया योगाभावे आत्मनेपद निवृत्त्या
यदा तृतीया योगानास् तद आत्मनेपद निवृत्ति स्यात् आत्मनेपदस्य चरितार्थः न भवितुमर्हति इति विषये तत्र धातुः तृतीया योग संवाद इति कैयटेन उक्तम् इति वर्तते। भाष्यकारः अत्र कथयति उभौ लोके संचरसीमं चामुञ्च देवल। उभौ लोको संचरसि इमं चामुञ्च देवल। अत्र किमपि अत्र एतद् वाक्यं कस्यापि पुराणे विशेषस्य वर्तते यत् हे देवल त्वम् उभौ लोके इमं लोकम अमुं लोकम च उभौ लोकौ संचरसि। अत्र संचरसि इति प्रयोगः, अतएव संचरसि इति प्रयोगः। कथम्? अत्र तृतीयान्तेन पदेन युक्तं संचर इति धातुर्नास्ति, फलतः अत्र न भवति। तृतीयायुक्ते माने अत्र प्राप्नोति, अत्रापि हि तृतीया योग, अत्र तृतीया योगात्र स्यात् तत्र अत्रापि आत्मनेपदं स्यात् इति एतस्य तात्पर्यं वर्तते। अत्र प्रभवति प्रश्नः अत्रापि तृतीयया योगः इति। यया योगः अर्थात कस्यापि कार्यस्य विधाने किंचित करणं भवति। यदा करणं भवति तदा तस्मिन् करणत्वेन विवक्षिते पदे तृतीयापि भवति। यद्यपि अत्र तृतीयान्तं पदं न श्रूयते तथापि तत्र स्यादेव इति एवं रीत्या अत्रापि तृतीयया योगः अस्ति, फलतः अत्र संचरसि इति कथं वर्तते एतस्य विषये भाष्यकारः सम्पादयति। एवं तर्हि तृतीया युक्तात् इत्युच्यते। तृतीयायाः योगः भवतु, किन्तु सः योगः तत्र अस्माभिः कल्प्यते वा, तत्र तृतीयान्तं पदम् उच्चार्यते वा। यदा कल्पते तदा तत्र आत्मनेपदस्य नियमनं न भवति। यदा तत्र तृतीयान्तं पदम् उच्चार्यते तदा भवति इति विचारे एवं तर्हि तृतीया युक्तात् उच्यते। सर्वत्र च तृतीयाया योगः तत्र प्रकर्ष गतिः विज्ञास्यते साधीयः यत्र तृतीया योगः। क्वच साधीयः यत्र तृतीया श्रूयते। अर्थात तृतीयान्तस्य पदस्य तत् परिकल्पनम् अपि कर्तुं शक्यते, किन्तु परिकल्पितस्यापि योगः तत्र भवति अर्थविषये, किन्तु यत्र उच्चारणं भवति तृतीयान्तस्य पदस्य तेन युक्तं यदा तत्र संपूर्वक चर धातोः सिद्धं पदं क्रियापदं भवति संचरते इति रूपं। संचरते संचरेते संचरन्ते एवं रूपं यद् वर्तते पदं तत्रैव आत्मनेपदस्य नियमनं भवति। यत्र तृतीयां पदं न श्रूयते तत्र न भवति। तत्र कल्पितस्य तृतीयान्तस्य पदस्य योगे सत्यपि तत्र आत्मनेपदस्य नियमनं न भवति इति एतस्य विषयस्य तात्पर्यं वर्तते। इत्थम् अत्र विचारः अत्र सञ्जातः। अग्रेपि अत्र एकं सूत्रं वर्तते, दानश्च सा चेत् चतुर्थ्यर्थे इति सूत्रं वर्तते। दानश्च सा चेत् चतुर्थ्यर्थे इति सूत्रस्य किं तात्पर्यं? पूर्वं सूत्रस्य तात्पर्यं अस्माभिः ज्ञातव्यम्। अत्र सूत्रस्य स्वरूपमस्ति, तत्र अर्थः अस्ति संपूर्वकात् दान धातोः तृतीयान्तेन युक्तात् अत्र तत्र आत्मनेपदस्य नियमनं भवति। किन्तु कदा? तो तृतीयान्तेन युक्तात् युक्तं स्यात्, तृतीया चेत् चतुर्थ्यर्थे स्यात्। तृतीया चेत् चतुर्थ्यर्थे स्यात् तदा भवति। अत्र चतुर्थ्यर्थे तृतीया विधायकं किं सूत्रम्? पूर्वम् एतस्य ज्ञानं करणीयम्। यतोहि यावत्
तस्य चतुर्थ्यर्थे तृतीयान्तस्य पदस्य तत्र विधायकस्य सूत्रस्य ज्ञानं न स्यात् तावत् तथा ज्ञानं कथं भवितुमर्हति। एतस्मिन् विषये अत्र ज्ञातव्यं भवति। अत्र एवमस्ति यत् अत्र एकं तत्र सूत्रं वर्तते, तत्र किमस्ति तत् उच्यते एवं तो अत्र यत् सूत्रं वर्तते अत्र अशिष्ट व्यवहारे दाण प्रयोग चतुर्थ्यर्थी तृतीया इति वार्तिकमस्ति। अशिष्ट व्यवहारे दाण प्रयोग चतुर्थ्यर्थी तृतीया, अर्थात अशिष्ट व्यवहार विषये यदा दाण धातु प्रयोगः भवति तदा चतुर्थ्यर्थे विद्यमानं यत् पदं तस्मात् तृतीया विभक्तिर्भवति इति वार्तिकम् अस्ति। तस्य वार्तिकस्य विषयम् आदाय अत्र अशिष्ट व्यवहारे तु तृतीया विधीयते इति लिखितं वर्तते। तो सा चेत् तृतीया चतुर्थ्यर्थे उच्यते। कथं नाम तृतीया चतुर्थ्यर्थे स्यात्। एवं तर्हि अशिष्ट व्यवहारे दाणः प्रयोगे चतुर्थ्यर्थे तृतीया इति वार्तिकेन अशिष्ट व्यवहार तृतीया विधीयते इति अत्र वार्तिकं वर्तते। तत्र अशिष्ट व्यवहारे अनेन तृतीया विधीयते। यदा अनेन तृतीया विधीयते तदा आत्मनेपदं भवति। तेन दास्या संयच्छते वृषल्या संयच्छते। दास्या संयते वृषल्या संयच्छते इति विषयः अशिष्ट व्यवहारस्य। यः शिष्ट व्यवहारः वर्तते ब्राह्मणेभ्यः संप्रयच्छति इत्येवं रूपेण भवति। अत्र अशिष्ट व्यवहारः कः शिष्ट व्यवहारः कः इति विषये तावत् पूर्वं विचारणीयम्। यतो हि दास्या संयच्छते कामुकः। यः कामुकः सः दासः संयच्छते तां दासीम् अनुकूलयितुं तस्यै तत्र संप्रयच्छति इत्यर्थः। एवं तत्र तां वृषलीम् अनुकूलयितुं तथा करोति। किन्तु यः शिष्टः सः ब्राह्मणेभ्यः संप्रयच्छति, अर्थात् पुण्यं प्राप्तये तत्र पुण्य प्राप्तये तत्र ताभ्यः ब्राह्मणेभ्यः दानत्वेन ताभ्यः संप्रयच्छति इति कृत्वा सः शिष्ट व्यवहारः। तो दानादिकं शिष्ट व्यवहारः। किन्तु तत्र कामुक बुद्ध्या कस्यचित् तत्र दानं तत्र अशिष्ट व्यवहार इति कृत्वा अशिष्ट व्यवहार अत्र वर्तते। फलतः अत्र यदा अशिष्ट व्यवहार विषये तृतीयार्थे चतुर्थी यत्र वर्तते तस्मात् चतुर्थ्यर्थे तृतीया वर्तते तस्मात् तृतीयान्तात् पदात् यत् तृतीयान्तेन पदेन युक्तः यः दान धातुः संपूर्वकात् दान धातुः तत्र दानार्थक धातुः तस्मात् तत्र दान धातुः भवति। तस्मात् तत्र आत्मनेपदस्य नियमनं जायते। यद्येवं नार्थः अनेन अर्थात अनेन अशिष्ट व्यवहारेण तत्र प्रयोजनं नास्ति एवं अर्थात् तदा उच्यते केन इदानीं तृतीया भविष्यति आत्मनेपदं च। यदा एवं स्वरूपम् एतस्य न स्यात् तर्हि दाण धातोः संपूर्वकात् दाण धातोः केन सूत्रेण अत्र आत्मनेपदस्य नियमनं स्यात् तृतीया विभक्तिश्च भवेत्। यदा एतस्य
स्वयं तथा भवितुमर्हति। कथम उच्यते सहयुक्ते प्रधाने। तो सहयुक्ते प्रधाने इत्यनेन सहयोगस्य तत्र परिकल्पनं विधाय दास्या सह संयच्छते इति रूपेण स्यात्। तर्हि संयच्छते इति आत्मनेपदं कथं स्यात्? तदा उच्यते अत्र कर्मव्यतिहारः। तो कर्मव्यतिहारस्य सत्वात् अत्र कर्मव्यतिहार परिकल्प्य अत्र तत्र आत्मनेपदस्य नियमः स्यात्। एवं रीत्या शिष्टव्यवहारे तृतीया च विधीयते इति वार्तिकस्य दानस्य साप्रयस दानस्या चेत् चतुर्थ्यर्थ इति सूत्रस्य च प्रत्याख्यानं भगवता भाष्यकारेण एव रूपेण विहितम्। एतत् प्रत्याख्यानम् उचितम् अनुचितं वा भवितुमर्हति न वा एतस्मिन् विषये तत्र अनन्तरं श्वः वयं विचारं करिष्यामः। अधुना अत्र विरम्यते। जयतु संस्कृतं, जयतु भारतम्। सर्वेभ्यो नमः।